चंद्रमा वामपामायतनम् आयतनवान् भवते यः चन्द्रमस आयतनं वेद आयतनवान् भवते आपो वै चन्द्रमस आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनं वेद यः पर्जन्यस्यायतनं वेद आयतनवान् भवते आपो वै पर्जन्यस्यायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते संवत्सरो वा नक्षत्राणि वा अपामायतनो आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनो आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते संवत्सरो वा अपामायतनम् आयतनवान् भवते यः संवत्सरस्यायतनं वेद आयतनवान् भवते आपो वै संवत्सरस्यायतनम् आयतनवान् भवते य एवं वेद यो अप्सु नामं प्रतिष्ठितां वेद